सिद्धिर्भ्यः श्रीविद्याय नमो निरन्ताय नमो जय सर्वसारम् ॐ ह्रीं श्रीं क्लीं ऐं वं हंसं हं पं हं वं हं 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 सं सं तं तं पं पं झं झं झीं झीं श्रीं श्रीं द्रं द्रं क्रीं क्रीं द्रवे द्रवे नमो रते भूपते श्रीमते ॐ ह्रीं क्लं मं पापं खण्डे खण्डे जहि जहि दह दह पच पच पाचे पाचे ॐ नमो अनहं झं झीं श्रीं ह्रौं सं झं पं रः यः सः छां छीं छूं छै छै छौं छौं छं छः श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रं ह्रः द्रां द्रीं द्रवे द्रवे नमो रते भगवते श्रीमते ठः ठः अस्माकं श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा एवं अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवतः सर्वज्ञ परमेश्वरी परमपवित्राय नमो नमः।